नमस्ते। सम्प्रति वार्ताः श्रूयन्तां। प्रवाचकः डॉक्टर मारार्जी। प्रधानवार्ताः। केन्द्र आयव्ययपत्रकं मध्यमवर्गजनानां साधारणजनानां च हिताय भविष्यति इति लुलु व्यापारसङ्घमेधावी श्री एम्.ए. यूसफ अली। भारतेषु बहुमूल्य अभिनेत्री इति ख्यातिः प्रियंका चोप्रा सम्पादितवती। दुबाई अन्ताराष्ट्र विमानपत्तनस्थानं विश्वेषु प्रथमस्थानं सम्पादितं। वार्ताः सविस्तरम्। केन्द्रवित्तसचिवेन श्रीमती निर्मला सीतारामन् महाभागया अवतारितं केन्द्र आयव्ययपत्रकं मध्यमवर्गजनानां साधारणजनानां च हिताय भविष्यति इति लुलु व्यापारसङ्घमेधावी श्री एम्.ए. यूसफ अली प्रस्तावितवान्। आयविभागस्य अनुदानप्रख्यापनद्वारा उपभोक्तृव्यापारशाला सक्रियरूपेण एव वर्तिष्यते। अतः नूतन स्टार्टअप आदि संरम्भकाः अवसरान् लभेयुः इति च सः प्रस्तावयति। प्रादेशिक उत्पन्नानां विक्रयद्वारा कर्षकाणां वनितानां च अभिवृद्धिमपि सम्भवेत् इति स्वयं न्यवेदयत्। भारतेषु बहुमूल्य अभिनेत्री इति ख्यातिः दीपिका पदुकोण महतीम् अभिभूय प्रियंका चोप्रा सम्पादितवती। राजमौलेः नूतनचलच्चित्रे अस्याः प्रतिफलं 30 कोटिरूप्यकाणि अस्ति इति श्रुतिः। राजमौलेः अनामकस्य चित्रस्य प्रतीक्षितव्ययं 1,000 कोटिः अस्ति। प्रधान अभिनेता तेलुगुनटः श्री महेश बाबू च दशवर्षाभ्यन्तरे दुबाई विमानपत्तनस्थानं 70 कोटि यात्रिकान् स्वीकृत्य विश्वेषु प्रथमस्थानं सम्पादितं। 33 लक्षं विमानसेवाः वर्षेषु अचलन् च। अतीतवर्षे 9 कोटि अधिक यात्रिकाणां सुविधां चक्रुः इति विमानपत्तनाधिकारिणः अवदन्। धन्यवादः।